अभिवादये अहमस्मि लता। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। अथ प्रमुखाः वार्ताः। छत्तीसगढ़ राज्ये देशस्य आन्तरिकसुरक्षाविषयमभिलक्ष्य समाचर्यमाणस्य डीजीपी आईजीपी इति स्तरीयसम्मेलनस्य अद्य अन्तिमं दिनम्। प्रधानमन्त्रिणः नरेन्द्रमोदिनः उपस्थितौ सुरक्षितभारतस्य निर्माणाय जायमाना प्रारूपसज्जा। प्रतिमासिकम् अन्तिमं रविवासरसमानमेव प्रधानमन्त्री मोदी अद्यापि कुर्यात् मनसः वार्तां। मन की बात इति कार्यक्रमस्य आकाशवाणी दूरदर्शन समेतासु वाहिनीषु अद्य प्रातः 11 वादने भवेत् प्रसारणम्। संसदः शीतकालीनसत्रात् प्राक् अद्य समाचरितं स्यात् सर्वदलीयम् उपवेशनम्। सदनयोः सुचारु सञ्चालनाय समेषां राजनीतिकदलानां सहयोगं काङ्क्षते प्रशासनम्। राजधान्यां दिल्ल्यां प्रशासनसङ्घटनानन्तरं भारतीय जनता पार्टी इत्येतस्य दलस्य प्रथमं समाह्वानम्। नगरनिगमस्य 12 केन्द्रेषु स्यात् उपनिर्वाचनम् अद्य। आम आदमी पार्टी इत्येतेन दलेन समं साक्षात् स्पर्धा। अद्य सायं यावत् दितवा इत्येतस्य चक्रवातस्य दुष्प्रभावः तमिलनाडु पुदुच्चेरी आन्ध्रप्रदेशानां तटेषु भवितुं शक्नोति। सहस्रशः साहाय्य शिविराणि सक्रियाणि। जनाः गृहे एव स्थातुं तत्र परामृष्टाः। अन्ते तावत् अद्य चरमस्तरे स्यात् क्रिकेट हॉकी इति दलयोः स्पर्धा। भारत दक्षिणाफ्रीका मध्ये समारब्धा स्यात् एकदिवसीया क्रिकेट श्रृंखला। तत्रैव हॉकी इति प्रतियोगितायाम् अद्य अज़्लान् शाह टूर्नामेंट इति स्पर्धां जेतुं भारत बेल्जियम मध्ये संघर्षः। साम्प्रतं वार्ताः विस्तरेण। छत्तीसगढ़ राज्यस्य रायपुरे प्रवर्तमाने आरक्षिमहानिदेशकानां महानिरीक्षकाणां च अखिल भारतीयस्य सम्मेलनस्य अद्य अन्तिमं दिनमस्ति। प्रधानमन्त्री नरेन्द्र मोदी एतस्मिन् सम्मेलने सहभागितां समाचरति। सम्मेलनस्य विषयः विकसितं भारतं सुरक्षायाः आयामम् इति अस्ति। एतस्मिन् सम्मेलने वामपन्थोग्रवाद आतंकवाद निरोध आपदा प्रबन्धन महिला सुरक्षादिषु प्रमुखेषु भारतस्य सुरक्षा प्रकरणेषु विस्तृत चर्चा समाचरति। एतस्मिन् सम्मेलने देशस्य वरिष्ठाः आरक्ष्यधिकारिणः सुरक्षा प्रशासकाः च भागं गृह्णन्ति। अत्र सम्मेलने केन्द्रीय गृहमन्त्री, राष्ट्रीय सुरक्षा परामर्शदः, गृहराज्यमन्त्री, राज्यानां केन्द्रशासितप्रदेशानां च आरक्षिमहानिदेशकाः अथ केन्द्रीय आरक्षिसङ्घटनानां प्रमुखाः अपि उपस्थिताः सन्ति। तावत् गतदिने प्रधानमन्त्री नरेन्द्र मोदी रायपुरे स्थिते भारतीय प्रबन्धन संस्थाने अखिल भारतीय आरक्षि महानिदेशक महानिरीक्षकाणां 6तमस्य सम्मेलनस्य अध्यक्षतां कृतवान्। अत्रान्तरे प्रधानमन्त्री मोदी राष्ट्रिय सुरक्षायाः क्षेत्रे सर्वोत्तम प्रथानां नवाचाराणां च संविभाजनार्थम् एतं महत्वपूर्णम् अवसरं प्रतिपादितवान्। सहैव प्रधानमन्त्री सामाजिके सञ्चारपटले एक्स इत्यत्र लिखितवान् यत् रायपुरनगरे डीजीपी आईजीपी इति सम्मेलनस्य प्रथमदिवसे भारतस्य सुरक्षाव्यवस्थायाः विभिन्नेषु पक्षेषु विस्तृतविमर्शः अभवत्। अयम् अस्मिन् क्षेत्रे सर्वोत्तमप्रथानां नवाचाराणां च सम्प्रेषणं कर्तुं महान् मञ्चः अस्ति। वार्तायामग्रे तावत् प्रधानमन्त्री नरेन्द्र मोदी मनोगतं संवादं विधातुम् एतन्मासिकं मन की बात इत्यभिधस्य प्रसिद्धस्य कार्यक्रमस्य 88-तमम् अङ्कपरं नवीनं संस्करणम् अद्य प्रातः 11 वादने सम्बोधयेत्। तत्कालमेव एतस्य कार्यक्रमस्य साक्षात् प्रसारणम् आकाशवाण्याः, दूरदर्शनस्य च प्रसारवाहिन्याः अन्याभिः वाहिनीभिः च प्रसारयिष्यते। अथापि ततो विविधभाषासारिकाभिः अपि एतस्य कार्यक्रमस्य प्रसारणं भवेत्।
संसद्वार्तायां संसदः शीतकालीनं सत्रम् इति सोमवासरात् अर्थात् अद्य प्रभृति तत्र श्वः प्रभृति समारभते। सत्रारम्भात् पूर्वं संसदीयः कार्यमन्त्री किरेन् रिजिजू रविवासरे अर्थात् अद्य सर्वदलीयम् उपवेशनम् आकारितवान्। उपवेशने सदनस्य सुचारुरूपेण चालनाय सहमतिं विधातुम् असौ बलं दद्यात् इति। तत्रैव उभयोः सदनयोः कार्यजातम् आदाय अपि रविवासरे सायं महत्वपूर्णम् उपवेशनं भवेदिति। अद्य सायं 4 वादने संसद्भवनपरिसरे एतदुपवेशनं सम्भवति। राज्यसभायाः बिजनेस एडवाइजरी कमिटी इत्येतस्याः अपि महत्वपूर्णं समुपवेशनं स्यात्। तावत् अद्यैव सायं 5 वादने संसद्भवनपरिसरे लोकसभायाः बीएसी इत्येतस्य अपि उपवेशनम् आहूतमस्ति। एतेषु सर्वेषु उपवेशनेषु शीतकालीनसत्रस्य प्रकरणेषु विचारविमर्शः स्यात् इत्यवधेयम्। तत्रैव संसदः शीतकालीनसत्रस्य डिसेम्बर् मासस्य प्रथमदिनाङ्कात् पूर्वं राज्यसभायाः सांसदानाम् आचरणे नवीनं बुलेटिन् अर्थात् निर्देशख्यापकं प्रवर्तितम्। अस्मिन् कस्यापि वस्तुनः यथा विज्ञापनादिकस्य प्रदर्शने अवरोधः कृतः अस्ति। सांसदानां भाषणस्य अन्ते धन्यवाद, जय हिंद, वन्दे मातरं सदृशेषु शब्दानां प्रयोगो न स्यात् इत्यपि परामर्शः तत्र विहितः। कस्यापि मन्त्रिणः सदस्यस्य वा आलोचनायां सति प्रत्युत्तरं श्रोतुं सदने उपस्थितिः अनिवार्यतया स्यात्। सदने प्रमाणं दर्शने प्रमुखस्य च निर्णयानाम् आलोचनायाम् अपि प्रतिबन्धः निर्दिष्टः। इमे निर्देशाः संसदीय परम्परासु आधृताः सन्ति। यत्र भाजपादलेन इमे निर्देशाः सम्यक् कथिताः तत्रैव विपक्षिदलेन विरोधः कृतः अस्ति। एतस्मिन् सत्रे प्रथमवारम् उपराष्ट्रपतिः सीपी राधाकृष्णन् वर्यः उच्चसदनस्य अध्यक्षतां करिष्यति इति अवधेयम्। दिल्ली नगरनिगमस्य 12 वार्ड अर्थात् निकायानाम् उपनिर्वाचनेभ्यः अद्य मतदानं भवेत्। मतदानं प्रातः 7:30 वादनात् आरभ्य सायं 5:30 वादनं यावत् वर्तते। येषु निकायेषु उपनिर्वाचनमस्ति तेषु मुंडका, शालीमार बाग बी, अशोक विहार, चांदनी चौक, चांदनी महल, द्वारका बी, डिचाऊ कला, नारायणा, संगम विहार ए, दक्षिणपुरी, एससी, ग्रेटर कैलाश, विनोद नगर च सम्मिलिताः सन्ति। इमे निकायाः मुंडका, वजीरपुर, मटियाला, नजफगढ़, राजेंद्र नगर, देवली, पटपड़गंज विधानसभा क्षेत्रेषु अंतर्भूताः सन्ति। मतगणना डिसेम्बर् मासस्य 3 दिनाङ्के नियता अस्ति। निष्पक्ष मतदानं सुनिश्चेतुं 43,000 मतदानस्थलेषु 80,500 मतदानकेन्द्राणि निर्मितानि सन्ति। आयोगेन तत्र मतदानकेन्द्रेषु QR कोड इति आंकिकीयानुशंसापराणि परिज्ञानानि कृतानि। यैः मतदातारः मतं प्रदाय अन्तर्जालमाध्यमेन स्वकं फीडबैक इति विमर्शं दातुं शक्नुवन्ति। श्रीलङ्कादेशे विनाशस्य पश्चात् दित्वा चक्रवातम् अद्य सायं यावत् भारततटं प्रति वर्धते। एतत् सन्ध्याय एव तमिलनाडु, पुदुच्चेरी इत्यनयोः सङ्केतः प्रवर्तितः। केषुचित् स्थलेषु अतिवर्षाणाम् आशंका अपि अस्ति। तटवर्तिराज्येषु तीव्रवाताः प्रवान्ति, केषुचित् च स्थानेषु वर्षाः भवन्ति। तावत् दितवा इत्येतस्य चक्रवातस्य दुष्प्रभावं निध्याय तमिलनाडु, पुदुच्चेरी, आन्ध्रप्रदेशेषु सहस्रशः साहाय्यशिबिराणि सक्रियाणि सन्ति। जनाः गृहे एव स्थातुं तत्र परामृष्टाः अपि सन्ति। भारतस्य उपराष्ट्रपतिः सीपी राधाकृष्णन् वर्यः अद्य कुरुक्षेत्रं गच्छेत्। एतदवसरे सः NIT अर्थात् राष्ट्रीय प्रौद्योगिकी संस्थानस्य कुरुक्षेत्रस्य 20तमे दीक्षान्तसमारोहे मुख्यातिथित्वेन उपस्थितः भवेत्। तत्र उपराष्ट्रपतिः छात्रान् सम्बोधयेत्। तेभ्यः तेषां शैक्षणिके, व्यावहारिके च जीवने सफलतायै शुभकामनाः दद्यात्। अनेन सहैव सः अन्ताराष्ट्रीय गीता महोत्सवेन सह आयोज्यमाने अखिल भारतीय देवस्थान सम्मेलने अपि मुख्यातिथित्वेन भवेत् उपस्थितः।
खेलवार्तायां भारत दक्षिण अफ्रीका इति दलयोः क्रीडात्रयस्य एकदिवसीय श्रृंखला रविवासरे अर्थात् अद्य प्रभृति आरभते। अद्य तावत् प्रथमा क्रीडा रांची प्रांगणे नियता वर्तते। तत्रैव दक्षिणाफ्रीका दलात् निकषस्पर्धा श्रृंखलायां पराजयं लब्ध्वा केएल राहुलस्य नेतृत्वे भारतं विजयाय उत्साहितं स्यात् इति। सुल्तान अजलान शाह चषक स्पर्धायां हॉकी इति प्रसिद्ध क्रीडायां भारतेन कैनडा दलं 14-3 अंकान्तरालेन पराभूतम्। ततः रविवासरे अर्थात् अद्य चषक स्पर्धायाः अन्तिमाय निर्णायकद्वन्द्वाय च भारतदलं बेल्जियम इत्येतत् दलं विरुध्य क्रीडारणे भविष्यति। अथापि भारतं सुल्तान अजलान शाह चषक स्पर्धां षष्ठं वारं विजेतुं सन्नद्धं स्यात्। एतेन सहैव वार्ता संस्करणमेतद् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् शुभं भूयात्।